अथ श्री प्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषदृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः, सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढाः, ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां। नित्यं प्रविद्य धनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ, देवः प्रदोषसमयेऽनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो, वेणुं दधस्पङ्कजौ, स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवाः समन्ताः स्थिताः, सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य, विद्याधरामरवराप्सरसां गणाश्च। येन्ये त्रिलोकनिलया सहभूतवर्गः, प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव, पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधने ज्यमाने, सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः, प्रतिगर्भयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी, तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत, जय सर्वसुराध्यक्ष जय सर्वसुरार्चित। जय सर्वगुणातीत जय सर्ववरप्रद, जय नित्यनिराधार जय विश्वम्भराव्यय। जय विश्वैकवन्द्येश जय नागेन्द्रभूषण, जय गौरीपते शम्भो जय चन्द्रार्धशेखर। जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय, जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन। जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन, जय दुस्तरसंसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः, सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च, महाशोकनिविष्टस्य महारोगातुरस्य च। ऋणभारपतितस्य दह्यमानस्य कर्मभिः, ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्रः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम्, आर्ताढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरम्। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः, ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः, नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमारिसन्तापः समं यान्तु महीतले, सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं
पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मदेवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्ध्यौ सर्वत्र जयसिद्ध्यौ च विनियोगः। अथ स्तोत्र। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्याब्रवीद् राम अगस्त्यो भगवांस्तदा
राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेष सृजति प्रभुः पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्ता ततो गत्स्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा
धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत् अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभष्यमाणः निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्रीप्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमेश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्ता स्थितः सेवन्ति तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्रीप्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वेकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर दारिद्र्यः प्रार्थयेद्वेवं
प्रदोषे गिरिजापतिम् आर्थाढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापदः दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्च दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवची स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीगणेशाय नमः। ॐ अस्य
आदित्यहृदयस्तोत्रागस्त्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मादेवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्ध्यौ सर्वत्र जयसिद्ध्यौ च विनियोगः। अथ स्तोत्र ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् राम अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान् हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेष सृजति प्रभुः पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च
यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्ता ततो गत्स्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा जयार्थं समुपागतम् सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत् अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभष्यमाणः निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्रीप्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमेश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रविद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नित्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमयेऽनु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्ताः स्थिताः सेवन्ति तमनुप्रदोषसमये देवं मृणानि पतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येन्ये त्रिलोकनिलया सहभूतवर्गः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्रीप्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वेकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धो
जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्ताढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरं दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापदः दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं
मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मादेवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्ध्यौ सर्वत्र जयसिद्ध्यौ च विनियोगः। अथ स्तोत्र ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् राम अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान् हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने
कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तमेष सृजति प्रभुः। पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्स्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतम्। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभष्यमाणः। निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्रीप्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि। सारं ब्रवीम्युपनिषदृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः। सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे। येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढाः। ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां। नित्यं प्रविद्य धनधान्यकलत्रपुत्र। सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं। गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवः प्रदोषसमयेऽनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ। स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्ताः स्थिताः। सेवन्ति तमनुप्रदोषसमये देवं मृडानी पतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च। येन्ये त्रिलोकनिलया सहभूतवर्गः। प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः। प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्योपरिहारार्थं शरणं यातु शङ्करम्।
अथ श्री प्रदोषि स्तोत्रम्। जय देव जगन्नाथ जय शंकर शाश्वत, जय सर्वसुराध्यक्ष जय सर्वसुरार्चित, जय सर्वगुणातीत जय सर्ववरप्रद, जय नित्य निराधार जय विश्वम्भराव्यय, जय विश्वेकवन्द्येश जय नागेन्द्रभूषण, जय गौरीपते शंभो जय चंद्रार्धशेखर, जय कोट्यर्क संकाश जयानंत गुणाश्रय, जय भद्र विरूपाक्ष जयाचिन्त्य निरंजन, जय नाथ कृपा सिंधो जय भक्तार्तिभंजन, जय दुस्तर संसार सागरोत्तारण प्रभो, प्रसीद मे महादेव संसारार्तस्य विद्यतः, सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर, महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर, दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम्, आर्ताढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरम्, दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः, ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर, शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः, नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः, दुर्भिक्षमारिसन्तापः समं यान्तु महीतले, सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः, एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं, ब्राह्मणान् भोजयेत् पाश्चात् दक्षिणाभिश्च पूजयेत्, सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणीरिति बीजं, सूर्य इति शक्तिः, आदित्य इति कीलकं, श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं, तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं, देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं, ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा, घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे, आदित्यो लोचने पातु श्रुति पातु प्रभाकरः, घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा, जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः, स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः, अहस्करः पातु हस्तौ हृदयं पातु भानुमान्, मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः, द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी, उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः, जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः, पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः, वेदत्रयात्मक स्वामिन् नारायण जगत्पते, आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः, स्तोत्रेणानेन सन्तुष्टो
वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मादेवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्ध्यौ सर्वत्र जयसिद्ध्यौ च विनियोगः। अथ स्तोत्र ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्याब्रवीद् राम अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान् हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमोभेदी ऋग्यजुःसामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः
जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते। ब्रह्मिशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तमेष सृजति प्रभुः। पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्स्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभष्यमाणः। निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्रीप्रदोषस्तोत्राष्टकम्। श्रीगणेशाय नमः। सत्यं ब्रवीमि परलोकहितं ब्रवीमि। सारं ब्रवीम्युपनिषदृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्य जन्तोः। सारोऽयमेश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे। येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढाः। ते जन्म जन्म मनसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां। नित्यं प्रविद्य धनधान्यकलत्रपुत्र। सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनित्रीं। गौरीं निवेश्य कनकाचितरत्नपीठे। नित्यं विधातुमभिवाञ्छति शूलपाणौ। देवः प्रदोषसमयेऽनु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधस्पङ्कजौ। स्तालोकेद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपुटैर्देवः समन्ता स्थितः। सेवन्ति तमनुप्रदोषसमये देवं मृडानी पतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च। येन्ये त्रिलोकनिलया सहभूतवर्गः
प्राप्ते प्रदोषसमये हरपार्श्वसंस्थः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यः। तस्मिन् महेशे विधने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथः। एष ते तनयः पूर्व जन्मनि ब्रह्मणोत्तमः प्रतिगहर्वयोनिन्येन दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्योपरिहारार्थं शरणं यातु शङ्करम्। अथ श्री प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वम्भराव्यय जय विश्वेकवन्द्येश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपतितस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यः प्रार्थयेद्वेवं प्रदोषे गिरिजापतिम् आर्ताढ्यो वाथ राजावो प्रार्थयेद्वेवमीश्वरम्। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमारिसन्तापः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पाश्च दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्
मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मदेवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्ध्यौ सर्वत्र जयसिद्ध्यौ च विनियोगः। अथ स्तोत्र ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् राम अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान् हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी
ऋग्यजुःसामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेष सृजति प्रभुः पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्ता ततो गत्स्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत् अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभष्यमाणः निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति।